ॐ प्रजापतिस्त्रियायशः मुष्कयोरदधात्सवम् कामस्य तृप्तिमानन्दम् तस्याग्ने भाजयेहमा मोदः प्रमोदानन्दः मुष्कयोर्निहितः सपः श्रुत्वेव कामस्य तृप्त्यादि दक्षिणानाम् प्रतिग्रहे मनसश्चित्तमाकूरिम् वाचः सत्यमशीमहि पशूनाम् रूपमन्नस्य यशस्वीश्च यथाम् मयि यथाहमस्यातुपक्स्त्रियै पुमान् यथा स्त्री तृप्यति पुंसि प्रिये प्रिया एवम् भगस्य तृप्याणि यज्ञकाम्यः प्रियः तदामीत्यग्निर्वदति तथेति वायुराहतत् हन्तेति सत्यम् चन्द्रमाः आदित्यः सत्यमोमिति आपस्तत्सत्यमाभरन् यशो यज्ञस्य दक्षिणा प्रजते कामः समृद्ध्यता ॐ यज्ञो मे कामः समृद्ध्यता श्रियो मे कामः समृद्ध्यता पशवो मे कामः समृद्ध्यता साम्राज्यम् भोज्यम् साराज्यम् वैराज्यम् पारमेश्वरम् राज्यम् महाराज्यमाधिपत्यमयम् ध्रुवन्ते राजा वरुणो ध्रुवम् देवो बृहस्पतिः ध्रुवन्ध इन्द्रश्चाग्निस्त्रराष्ट्रहारयता ध्रुवम् अक्षदारोपणमुहूर्तस्य मुहूर्तो स्मृति भवन्तो महान्तो अक्षदारोपणमुहूर्तस्य मुहूर्तोऽस्तु ఒక ఆనందప్రదమైనటువంటి ఒక శుభవార్త భద్రాచల దేవ్ ఈ క్షేత్రాన్ని విశ్వతోముఖమైనటువంటి వైభవాన్ని కలిగించిన మహనీయులు భక్తరామదాసు గారు వారి కీర్తనలు చాలా ఉన్నాయి ఇంకా అవన్నీ కూడా మనకి రికార్డెడ్గా రాలేదు వారి సాహిత్యము చాలా గొప్పది ఉంది వారి తర్వాత ఉండే దాస ఏవమేతత్ పురావృత్తం ఆఖ్యానం భర్త